वेताल भैरवौ जातौ पृथिव्यां नरवेश्मानि यथा भृङ्गी महाकालव्युत्पन्नौ प्राक् तथा शृणु इति स्वयं महादेव मानुषीं योनिमाश्रितः पार्वती च स्वयं जाता नरयोनिमा निन्दिता इयं ते मानुषीमूर्ति प्रिये तारावतीति या भृङ्गमहाकालयोस्ते जन्मानो विदिता स्वयं त्वत्तो ह्यनन्यतान्तोऽहं नान्यं गन्तुमिहोत्सहे त्वमिदानीं स्वयं चास्यां मूर्त्यां प्रवेशभामिनी तत उत्पादयिष्यामि महाकालं च भृङ्गिणं प्रविवेश ततो देवै स्वयं तारावती तनौ महादेवोऽपि तस्यातु कामार्थं समुपस्थितः ततः सा पर्णयाविष्टा देवी तारावती सती कमलानं महादेवं स्वयं एवाभजनमुदा तस्मिन् काले भवद्गर्गः कपालली चास्ति माल्यधृक् विभत्सवेषो दुर्गन्धः फलितोऽतिविरूपधृक् कमवसाने तस्यां तु सद्यो जातं सुतद्वयम् अभवन्नपशातुं तथा शाखामृगाननं योऽसौ महाभैरवाख्यः सकाय शरभोहरः भैरवः पृथगेवायं गणाध्यक्षो हरात्मजः योऽसौ महाभैरवाख्यः सकाय शरभोहरः भैरवः पृथगेवायं गणाध्यक्षो हरात्मजः।